बॉस डेस्कटॉप अधिकृत्य स्पोकेन ट्यूटोरियल् इत्यस्मिन् वर्गे भवतां स्वागतम्। अस्मिन् पाठे वयं बॉस डेस्कटॉप इत्यस्य परिचयं प्राप्स्यामः। अस्य कृते बॉस लिनक्स 342 इत्यस्य प्रयोगः मया क्रियते। अहं स्लाइड्स् अवनयामि। अधुना भवन्तः बॉस डेस्कटॉप पश्यन्तः सन्ति। भवन्तः उपरि वामभागे कोणे मेन् मेनु इति द्रष्टुं शक्नुवन्ति। तद् उद्घाटयितुं Alt+F1 नोत्तुं शक्नुवन्ति अथवा एप्लिकेशन इत्यस्य उपरि नोत्तुं शक्नुवन्ति। एप्लिकेशन मेनु इत्यस्मिन् ये प्रयोगाः स्थापिताः सन्ति ते वर्गीकृतरूपेण दृश्यन्ते। मेनु इत्यस्मिन् स्थितानां मुख्यानां प्रयोगानां विषये परिचिताः भवामः। तर्हि क्रमशः एप्लिकेशन्स्, एक्सेसरीज़, कैल्कुलेटर इत्यत्र गच्छामः। कैल्कुलेटर इत्येतत् अङ्कगणितस्य, वैज्ञानिकस्य, आर्थिकस्य च गणनायाः साहाय्यं करोति। वयं कैल्कुलेटर इत्यस्य उपरि नुत्वा तद् उद्घाटयामः। किञ्चित् सरलाकलनस्य अभ्यासं कुर्मः। 5 into 8 इति टङ्कयित्वा इक्वल टु चिह्नं नुदामः। इक्वल टु इत्यस्य चिह्नस्य स्थाने Enter अपि नोत्तुं शक्नुमः। अधुना पिधानस्य चिह्नं नुत्वा कैल्कुलेटर तः बहिः आगच्छामः। अधुना अपरं किञ्चन प्रयोगं पश्यामः। तन्निमित्तं एप्लिकेशन्स् प्रति गत्वा पुनः एक्सेसरीज़ प्रति गच्छन्तु। तत्र गेदित् टेक्स्ट् एडिटर इत्यस्य उपरि नुत्वा उद्घाटयन्तु। अधुना स्क्रीन् मध्ये गेदित् टेक्स्ट् एडिटर पश्यामः। अहम् अधुना किञ्चित् टङ्कयामि, रक्षामि च। हेल्लो वर्ल्ड इति टङ्कयामि। रक्षणार्थं Ctrl S नोत्तुं शक्नुमः अथवा फिले उपरि गत्वा सवे नोत्तुं शक्नुमः। पश्यन्तु, अहं फिले उपरि गत्वा सवे नुदामि। अधुना किञ्चन लघु डायलॉग बॉक्स उद्घटति। एतत् फिले इत्यस्य नाम, तस्य रक्षणस्थानं च पृच्छति। अहं नामनिमित्तं helloटीएक्सटी इति टङ्कयामि। रक्षणस्थानार्थं डेस्कटॉप इति चिनोमि। अनन्तरं सवे इत्यस्य उपरि नुदामि। अधुना गेदित् पिधानं कृत्वा अस्माभिः निर्मितं फिले डेस्कटॉप मध्ये रक्षितम् उत न इति पश्यामः। इदानीं पिदधातु। अधुना डेस्कटॉप मध्ये helloटीएक्सटी इति फिले द्रष्टुं शक्नुमः। अर्थात् निर्मितं टेक्स्ट् फिले रक्षितम् अभवत्। एतत् चिह्नोपरि वारद्वयं नुत्वा उद्घाटयामः। अहो, अस्माभिः यत् टङ्कितं तत् आगतम्। वयम् एवं विविधासु स्थानीयभाषासु अपि अत्र लेखितुं शक्नुमः। अधुना तत् कथं करणीयमिति पश्यामः। गेदित् टेक्स्ट् एडिटर मध्ये Ctrl अपि च स्पेस् बार नुदतु। भवन्तः दक्षिणपार्श्वे अधः लघु बॉक्स पश्यन्ति। तस्योपरि नुदन्तु। तत्र हिन्दी इति चिन्वन्तु। इन्स्क्रिप्ट इति चिन्वन्तु। अहं हेल्लो वर्ल्ड इति टङ्कयामि। पश्यन्तु, लेखः हिन्दी इन्स्क्रिप्ट प्रति परिवर्तितमस्ति। अधुना अहं हिन्दी इति चित्वा फोनेटिक इति चिनोमि। अहं फोनेटिक उपयुज्य वेल्कम इति टङ्कयामि। पश्यन्तु, वेल्कम इति पदं हिन्द्यां टङ्कितमस्ति। अधुना रक्षितुं सवे इत्यत्र नुदन्तु। अधुना टेक्स्ट् एडिटर पिधाय एक्सेसरीज़ मध्ये टर्मिनल इत्यस्य विषये पश्यामः। तर्हि क्रमशः एप्लिकेशन, एक्सेसरीज़, टर्मिनल इत्यत्र गच्छामः। टर्मिनल इत्यस्य अपरं नाम कमाण्ड लाइन् इति अस्ति। यतोहि इतः वयं सङ्गणकाय आदेशं दातुं शक्नुमः। यथार्थतया एतत् गुइ अपेक्षया शक्तियुतमस्ति। तर्हि एतदनुभवार्थं सरलादेशं दद्मः। एलएस टङ्कयामः, Enter नुदामः च। इदानीं वर्तमाने डायरेक्ट्री इत्यस्मिन् विद्यमानानि फाइल्स्, फोल्डर्स् च द्रष्टुं शक्नुवन्ति।
अत्र होमे फोल्डर इत्यस्मिन् विद्यमानानि फाइल्स् फोल्डर्स् च दर्शयति। वयं किं नाम होमे फोल्डर इति अग्रे पश्यामः। एतत् सम्बद्धे लिनक्स स्पोकेन ट्यूटोरियल् मध्ये टर्मिनल कमाण्ड्स् विषये सम्यक्तया विवरणं दत्तमस्ति। टर्मिनल इति प्रयोगस्य पिधानं कुर्वन्तु। अधुना वयम् अपरं प्रयोगं प्रति गच्छामः। सः प्रयोगः अस्ति आइसवीजल वेब ब्राउजर। एतत् बॉस ऑपरेटिंग सिस्टम् मध्ये औत्सर्गिकं ब्राउजर अस्ति। एतत् उद्घाटयितुं क्रमशः एप्लिकेशन्स्, इंटरनेट, आइसवीजल वेब ब्राउजर इत्यत्र नुदामः। आइसवीजल इत्येतत् फायरफॉक्स इत्यस्य रिब्रांडेड आवृत्तिः अस्ति। एतस्य उपयोगेन वयम् अस्माकम् ईमेल द्रष्टुम् अपि च आवश्यकविषयविज्ञानं च प्राप्तुं शक्नुमः। अधुना गूगल जालपुटं गच्छामः। एड्रेस बार इत्यत्र शीघ्रं गन्तुं F6 नुदन्तु अथवा अत्र एड्रेस बार इत्यत्र नुदन्तु। अहं www.google.co.in इति टङ्कयामि। टङ्कनावसरे आइसवीजल कांश्चन विकल्पान् सूचयति। तेषु एकं चेतुं शक्नोति अथवा सम्पूर्णमपि टङ्कयित्वा Enter नुदन्तु। वयमधुना गूगल इत्यस्य अन्वेषकपृष्ठे स्मः। अधुना अन्वेषकपृष्ठे स्पोकेन ट्यूटोरियल् इति टङ्कयतु। स्पोकेन ट्यूटोरियल् जालपुटं प्राथम्येन सूच्यां दृश्यते। तस्योपरि नुदन्तु। तदा वयं स्पोकेन ट्यूटोरियल् इत्यस्य होमे पेज प्रति गच्छामः। अधुना एतत् पिधाय अग्रे सरामः। इदानीं क्रमशः एप्लिकेशन्स्, ऑफिस इत्यत्र गच्छामः। अत्र लिब्रे आफिस इत्यस्य विकल्पाः यथा राइटर, कैल्क, इम्प्रेस् इत्यादयः सन्ति। एते लिब्रे आफिस सूट् इत्यस्य वर्ड प्रोसेसर, स्प्रेडशीट्, प्रेजेन्टेशन् चेति प्रयोगाः सन्ति। अस्माकं जालपुटे एतेषां विषये स्पोकेन ट्यूटोरियल्स् सन्ति। वयं तानि द्रष्टुं शक्नुमः। अधुना वयं साउण्ड एण्ड वीडियो मेन्यू पश्यामः। एतदर्थं एप्लिकेशन गत्वा साउण्ड एण्ड वीडियो गच्छामः। एषः विकल्पः बॉस ऑपरेटिंग सिस्टम् मध्ये विद्यमानानि विविधप्रकारकाणि प्लेयर्स् सूचिबद्धं करोति। भवन्तः एतेषु यत्किमपि एकं विकल्पं भवतां वीडियो अथवा ऑडियो सञ्चिकां चालयितुम् उपयोक्तुं शक्नुवन्ति। अधुना कतिचन महत्त्वपूर्णविषयान् पश्यामः। तन्निमित्तं प्लेसेस् इत्यत्र गच्छन्तु। अत्रत्यः प्रथमविकल्पः अस्ति होमे फोल्डर इति। तद् उद्घाटयामः। प्रत्येकमपि उपयोगकर्तुः बॉस ऑपरेटिंग सिस्टम् मध्ये किञ्चन होमे फोल्डर भवत्येव। होमे फोल्डर इत्युक्ते किञ्चन गृहमिव यत्र च सर्वाः सञ्चिकाः, सन्धारिकाः च सङ्ग्रहीतुं शक्नुमः। अत्र अस्माकम् अनुमतिं विना न केनापि आगन्तुं शक्यते। अनुमतिविषयकम् अधिकविवरणं भवन्तः अस्माकं जालपुटे लिनक्स स्पोकेन ट्यूटोरियल् मध्ये प्राप्तुं शक्नुवन्ति। वयम् अस्माकं होमे फोल्डर मध्ये डेस्कटॉप, डॉक्युमेंट, डाउनलोड्स, म्यूजिक इत्यादयः सन्धारिकाः द्रष्टुं शक्नुमः। लिनक्स मध्ये सर्वमपि सञ्चिका एव भवति। अधुना डेस्कटॉप सन्धारिकां तस्योपरि वारद्वयं नोदनेन उद्घाटयामः। अहो, अत्र वयं helloटीएक्सटी सञ्चिकां द्रष्टुं शक्नुमः यच्च गेदित् टेक्स्ट् एडिटर मध्ये रक्षितवन्तः आस्म। अतः एषा सन्धारिका अपि च डेस्कटॉप इति एते समाने स्तः। अधुना अहम् इमां सन्धारिकां पिदधामि। इदानीं वयं डेस्कटॉप इत्यस्य थीम् परिवर्तयामः। दक्षिणकोणे विद्यमानं यूजरनेम इतीदं नुदतु। अत्र उपयोक्तृनाम स्पोकेन इति अस्ति। अतः अहं स्पोकेन इत्यस्योपरि नुदामि। अधुना सिस्टम् सेटिंग विकल्पस्योपरि नुदन्तु। सिस्टम् सेटिंग नाम्ना किञ्चन संवादपेटिका दृश्यते। बैकग्राउण्ड आइकॉन इत्यस्योपरि नुदन्तु। दृश्यमानसूच्यां यत्किमपि बैकग्राउण्ड चिन्वन्तु। अधुना भवतां नूतनं बैकग्राउण्ड प्रदृश्यते। संवादपेटिकां पिदध्मः। वयमधुना एप्लिकेशन मेन्यू इत्यस्याधः विद्यमानं सिस्टम् टूल इति विकल्पं पश्यामः। अस्मिन् मेन्यू मध्ये बहुमुख्यविकल्पाः सन्ति ये च भवतां डेस्कटॉप अपि च विविधानि एप्लिकेशन्स् व्यवस्थापयितुं साहाय्यं करोति। अधुना क्रमशः सिस्टम् टूल्स्, एडमिनिस्ट्रेशन्स्, सिनेप्टिक् पैकेज मैनेजर इत्यत्र गच्छन्तु। अधुना अनुक्षणं भवन्तः पासवर्ड दृढीकरणार्थं पृष्टाः भवन्ति।
भवन्तः भवताम् एड्मिन् पास्वर्ड् नुत्वा अथेन्टिकेशन् इत्यत्र नुदन्तु सिनेप्टिक् पैकेज मैनेजर विषये अस्यामेव शृङ्खलायाम् अपरपाठे विवरणं विद्यते अत्र असौ पाठः समाप्यते अस्मिन् पाठे बॉस डेस्कटॉप मेन् मेनु अपि च बॉस डेस्कटॉप मध्ये विद्यमानानि बहुविधवैशिष्ट्यानि ज्ञातवन्तः अधो विद्यमाने लिंक मध्ये उपलभ्यमानं वीडियो पश्यन्तु एतत् प्रकल्पस्यास्य सारांशं वदति भवतां समीपे यदि उत्तमं बैंडविड्थ नास्ति तर्हि एतत् अवचित्य पश्यन्तु स्पोकेन ट्यूटोरियल् प्रकल्पगणः एतान् पाठान् उपयुज्य कार्यशालाः चालयति ये च ऑनलाइन परीक्षायाम् उत्तीर्णाः भवन्ति तेभ्यः प्रमाणपत्रमपि दीयते अधिकविवरणार्थं contact@spoken tutorial.org इत्यत्र लिखन्तु स्पोकेन ट्यूटोरियल् इत्ययं प्रकल्पः टाल्क तो a टीचर इत्यस्य प्रकल्पस्य भागः अस्ति यस्य विषये राष्ट्रियसाक्षरतामिशन् इति संस्था आईसीटी इत्यस्य माध्यमेन कर्तुं समर्थितवती अस्ति अस्य विषये spoken tutorial.org/nmeict-intro इति जालपुटे अधिकविवरणम् उपलभ्यमस्ति अस्य पाठस्य अनुवादकः प्रवाचकश्च ऐ ऐ टी बाम्बेतः वासुदेवः अस्ति सर्वेभ्यः धन्यवादः